विभक्ती माला अकारान्तं पुल्लिंग नाम देव देवः देवो देवाः प्रथमा देवं देवो देवान् द्वितीया देवेन देवाभ्यां देवैः तृतीया देवादेवाभ्यां देवेभ्यः चतुर्थी देवादेवाभ्यां देवेभ्यः पञ्चमी देवस्य देवयोः देवानां षष्ठी देवे देवयोः देवेषु सप्तमी हे देवो हे देवाः सम्बोधनम् अकारान्तं नपुंसकलिङ्गं नाम नमे वनं वने वनानि प्रथमा वनं वने वनानि द्वितीया वनेन वनाभ्यां वनेः तृतीया वनाय वनाभ्यां वनेभ्यः चतुर्थी वनाय वनाभ्यां वनेभ्यः पञ्चमी वनस्य वनयोः वनानां षष्ठी वने वनयोः वनेषु सप्तमी हे वने हे वनानि सम्बोधन आकारान्तं स्त्रीलिङ्गं नाम माला माला माले मालाः प्रथमा मालां माले मालाः द्वितीया मालया मालाभ्यां मालाभ्यः तृतीया मालया मालाभ्यः मालाभ्यः चतुर्थी मालया मालाभ्यः मालाभ्यः पञ्चमी मालया